इदम् आकाशवाण्याः दिल्ली केन्द्रमस्ति। संस्कृत सौरभमिति कार्यक्रमान्तर्गतम् अद्य भवन्तः वैदिकसाहित्ये सृष्टिविज्ञानम् इति विषयमाधृत्य वार्तां श्रोष्यन्ति। वार्ताकाराः सन्ति डॉ श्रुतिकान्त पाण्डेयः। जिज्ञासा, अन्वेषणम्, आविष्कारश्च मनुष्यजातस्य स्वाभाविकाः प्रवृत्तयः सन्ति। येषां सम्यक् उपयोगेन असौ गभीरेभ्यः वनेभ्यः गुहाभ्यश्च बहिरागत्य अद्यतनीयेषु महानगरेषु प्राप्तवान् अस्ति। जिज्ञासायाः व्याप्तिः विस्तारश्च अनन्तः अस्ति। अनया हि शरीरेण आरभ्य ब्रह्माण्डपर्यन्तं कस्यापि विषयस्य अन्वेषणं विधातुं शक्यते। एवं स्वीकृते सति सृष्टेः उत्पत्तिः, तस्याः घटकानाम् अभिज्ञानं, रचनाप्रक्रिया, लक्ष्यम्, उद्देश्यानां च प्रति मानवस्य जिज्ञासा पुराकालेनैव अवर्तत। पृथिव्याः अन्यभागिनिवासिनः सृष्टिसम्बद्धेषु विषयेषु अपि च किं च कथं च चिन्तितवन्तः इत्यस्य वर्णनं तु असम्भवं वर्तते। परं भारतीयसन्दर्भे वैदिकसाहित्ये एतादृशाः बहवः तथ्याः अवाप्ताः भवन्ति, ये अस्मिन् सन्दर्भे न केवलं तार्किकाः अपि तु विश्वसनीयाः अपि सन्ति। अतीवे प्राचीन सत्यपि एते आसाम्प्रतं न केवलं अतीव प्राचीने सत्यपि एते आसाम्प्रतं न केवलं प्रामाणिकत्वेन स्वीकृताः भवन्ति, अपि तु आधुनिकैः वैज्ञानिकैः आविष्कारैः सह समानरूपेण स्थापिताः जायन्ते। वेदास्तु निर्विवादेन विश्वस्य सर्वप्राचीनाः प्रामाणिकाश्च ग्रन्थाः सन्ति। वेदैः साकं ब्राह्मणग्रन्थाः, आरण्यकाः, उपनिषदाश्च वैदिकसाहित्ये परिगणिताः भवन्ति। वैदिकसाहित्ये बहूनां विषयाणां ज्ञानं संवलितमस्ति। एतेषु मानवीयाः, सामाजिकाः, वैज्ञानिकाश्च विषयाः समाहिताः सन्ति। स्वभावतः एतेषु विषयेषु सृष्टिरचनासदृशस्य वैज्ञानिकविषयस्य अपि ज्ञानम् अन्यतममस्ति। सामान्यतः कथ्यते यत् विज्ञानं तु अनुभूतज्ञानं भवति। तस्य विवरणम् अथवा विवेचनं वेदेषु कथं भवितुं शक्यते। परं वस्तुतः कस्यचिदपि प्रकारकस्य ज्ञानस्य अनेके माध्यमाः भवन्ति। वैदिकपरम्परानुसारेण ज्ञानं हि प्रत्यक्ष, अनुमान, उपमान, शाब्द, शास्त्र, अर्थापत्ति, अनुपलब्धिचादिभिः प्रमाणैः अवाप्यते। इतः परमपि आत्मज्ञानम् अथवा ध्यानं, साधना अथवा अन्तरान्वीक्षणेनापि ज्ञानस्य अवाप्तिः सम्भाव्या भवति। सायणाचार्यानुसारेण वेदस्य वेदत्वं प्रत्यक्षेण अनुमानेन च अगम्योपायस्य बोधने एवास्ति। एतेनैव कारणेन विश्वस्य प्राचीनतमेषु शास्त्रेषु वेद, ब्राह्मण, आरण्यक, उपनिषद् ग्रन्थेषु एतादृशाः सूत्राः ग्रथिताः सन्ति, येषां गहनचिन्तनेन वैज्ञानिक, प्रौद्योगिक, आभियान्त्रिक विषयेषु अपि सर्वविधज्ञानं प्राप्तुं शक्यते। वैदिकज्ञानं प्रतीकात्मकमस्ति। तेषां प्रतीकानां भाष्यं, व्याख्या च विविधग्रन्थेषु प्राप्यते। एतैः स्रोतोभिः ज्ञायते यद् वैदिकग्रन्थाः तादृशैः मन्त्रैः, सूत्रैश्च पूर्णाः सन्ति, येषां माध्यमेन स्पष्टतया ज्ञायते यत् मन्त्रद्रष्टारः ऋषयः जगतः मूलतत्त्वानां सृष्टिप्रक्रियायाः प्रकृतेश्च विविधानि कार्याणि अवबोधन्ति स्म। अस्मिन् सन्दर्भे प्राप्यमाणाः प्राचीनतमाः उल्लेखाः ऋग्वेदस्य नासदीयपुरुषसूक्तयोः, यजुर्वेदस्य हिरण्यगर्भसूक्ते, सामवेद अथर्ववेदयोः विविधमन्त्रेषु, बृहदारण्यक, कठ, तैत्तिरीय, छान्दोग्य उपनिषदानां मन्त्रेषु, अपि च दर्शनग्रन्थेषु, विशेषतः सांख्यसूत्रेषु उपलब्धाः सन्ति। एकं तथ्यम् अत्र विशेषरूपेण ज्ञातव्यमस्ति यत् सृष्टिप्रक्रिया भारते उत्पन्नानां सर्वेषामपि दर्शनानाम् अपरिहार्यः तत्त्वः अस्ति। आदिशङ्कराचार्येण स्वीये शारीरकभाष्ये सृष्ट्याः निर्माणप्रक्रियायाः सविस्तरं व्याख्यानं प्रस्तुतमस्ति। महर्षिणा दयानन्दस्वामिभिः अपि वैदिकानां सूत्राणां माध्यमेन स्वीये सत्यार्थप्रकाशे सृष्टिसम्बद्धानां तथ्यानाम् उद्धरणं विहितमस्ति। एवमेव अरविन्दयोगिना स्वीये द लाइफ डिवाइन ग्रन्थे सृष्टिसम्बद्धानां वैदिकसिद्धान्तानाम् अनुमोदनं विहितमस्ति। एषा शृङ्खला सुदीर्घा अस्ति। वैदिकसाहित्ये च प्रामाणिकस्य सृष्टिविज्ञानस्य उपस्थितिं प्रमाणयति। अस्माकं वैदिकर्षिभिः बहुकालपूर्वमुक्तमासीत् यत् पृथिवी स्वीये अक्षे परिभ्रमति, अन्तरिक्षे च धावति। ग्रहादिनक्षत्राः, आकाशं च परस्परम् आकर्षणशक्त्या बद्धाः सन्ति। ऋग्वेदे निगदितमस्ति यत् आकाशीयाः पिण्डाः विमानानाम् इव अन्तरिक्षे उड्डीयमानाः सन्ति। ऋग्वेदस्य नासदीये सूक्ते वर्णितमस्ति यत् ओम नासदासीत् नो असदासीत् तदानीं नासीद्रजो नो व्योमा परो यत्
किमावरीवः कुहकस्य शर्मन्नम्भः किमासीत् गहनं गभीरम्। अस्य अर्थः अस्ति यत् सृष्टिरचनायाः पूर्वं किमपि नासीत्, न तु पञ्चभूताः आसन्, नैव च तेषाम् अभावः अवर्तत, न जलमासीत् न हि व्योमः, सर्वत्रैव गहनं गभीरं रहस्यास्पदं च कुहकमासीत्। अस्मिन्नेव सूक्ते कथ्यते यत् यदा दिवसः रात्रिः प्रातः सन्ध्या च सदृशाः कालांशाः नैव अवर्तन्त, जीवनस्य विविधाः स्थितयः अपि नासन्, परमेतस्मिन् शून्ये अपि सृष्ट्याः परं कारणः चिद्रूपः अखण्डाकारः ईश्वरः एकात्मरूपे संस्थितः आसीत्। स एव परमशक्तिरूपेण ऊर्जारूपेण वा आसीत्, तस्मात् भिन्नं किमपि नासीत् इति निश्चितम्। सैव ईश्वरः सृष्टेः कारणभूतानाम् अवयवानां धारकः अवर्तत। अयं परमाव्यक्तसत्त्वः कालान्तरे विश्वं जनयितुम् इष्टयामास। तेन स्वर्णमयः ब्रह्माण्डः सक्रियः अभवत्। ततः प्रकृत्याः त्रिगुणैः सत्त्वरजस्तमसैः स्वीयेन वैकल्येन परमाणुषु घनत्वम् उपपादितम्। एतेन पदार्थाः उद्भूताः, प्रकृतिः सक्रिया सञ्जाता, विविधाः जलस्थल नभचराः उत्पन्नाः, अनन्तरं च मानव सृष्टिः समारब्धा। ऋग्वेदस्यैव हिरण्यगर्भसूक्ते उल्लिखितमस्ति यदेषा सृष्टिः सर्वप्रथम हिरण्यगर्भरूपे तिष्ठति। अस्य स्वरूपः अण्डाकारः स्वर्णवर्णश्च भवति। पाश्चात्यानां महाविस्फोटसिद्धान्तेऽपि सृष्ट्याः पूर्वरूपः यदि नेबुला नामेन ज्ञायते गोलाकारः उज्ज्वलवर्णश्च भवति। अस्य सूक्तस्य प्रथमे मन्त्रे उक्तमस्ति यत् ओम हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् स दाधार पृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेम। मन्त्रः कथयति यत् सृष्टेः प्रथमस्वरूपः हिरण्यगर्भः आसीत्। सायणेन हिरण्यगर्भस्य व्याख्या प्रजापतिरूपेण विहिता अस्ति। वैदिकसाहित्यस्य कतिपयेषु अन्येषु अपि ग्रन्थेषु ईश्वरस्य संज्ञा हिरण्यगर्भरूपेण अवाप्यते। एषः एवेश्वरः सर्वस्यास्य लोकस्य जनकः, पालकः, नियन्ता च अभवत्। अस्यैव वेदस्य पुरुषसूक्ते परमात्मना सृष्टिरचना विषये विवरणम् अवाप्यते। पुरुषसूक्तस्य समावेशः अन्येष्वपि वेदेषु किञ्चित् परिवर्तनेन दृश्यते। सूक्तस्य 13 मन्त्रे विराट् पुरुषस्य मनसा चन्द्रस्य, नेत्रेभ्यः सूर्यस्य, मुखात् अग्नेः, प्राणात् वायोः च उत्पत्तेः वर्णनमस्ति। एतेषां सर्वेषां सांसारिकानां प्राणिपदार्थानां औषधि वनस्पतीनाम् अनन्तरं मानवजातस्य उद्भवः सञ्जातः। अस्य सूक्तस्य 16 मन्त्रे एषा सृष्टिः यज्ञरूपेण व्याख्यायिता अस्ति। ईश्वरश्चास्य ब्रह्मा अथवा सम्पादकः अस्ति। अन्ये मन्त्रे ब्राह्मण क्षत्रिय वैश्य शूद्राणां वर्णानाम् उत्पत्तिः अनेनैव पुरुषवर्येण सामाजिक दक्षतायै कारिता इति उल्लिखितः अस्ति। सांख्यदर्शनानुसारेण सृष्टिः निर्माणं सत्त्वरजस्तमसानां गुणानां वैकल्येन सञ्जातम्। एतस्यानुसारेण विश्वस्य उत्पत्तिपूर्वं सत्त्वगुणः, रजोगुणः, तमोगुणश्च समानप्रमाणेन अवर्तन्त। सृष्टिकाले परमात्मनः इच्छाशक्त्या तेषु आकर्षणं विकर्षणं समुपजातम्। तदा सत्त्वप्रधानेन महता समष्टिचित्तः उद्भूतः, रजः प्रधानेन महत्तत्वेन समग्र बुद्धिः उत्पन्ना जाता, सत्त्वप्रधानेन अहङ्कारेण मनः उत्पन्नः, रजस्प्रधानेन अहङ्कारेण ज्ञानकर्मेन्द्रियाणि जातानि, तमस्प्रधानेन अहङ्कारेण रूपरसगन्धस्पर्शगन्धात्मकाः पञ्चतन्मात्राः सञ्जाताः, रजस्प्रधानेन अहङ्कारेण ज्ञानकर्मेन्द्रियाणि जातानि, तमस्प्रधानेन अहङ्कारेण रूपरसगन्धस्पर्शगन्धात्मकाः पञ्चतन्मात्राः सञ्जाताः। तैत्तिरीय आरण्यके उक्तमस्ति यदेतेभ्यः पञ्चभ्यः तन्मात्रेभ्यः क्रमशः आकाश, वायु, अग्निः, जल, पृथिव्याः पञ्चभौतिकतत्त्वाः आगताः। एतेषाम् उत्पत्तिक्रमः आकाशाद् वायुः, वायोः अग्निः, अग्नेरापः, अद्भ्यश्च पृथिवी अवर्तत। अत्रैव वर्णितमस्ति यत् पृथिव्या औषधयः, औषधिभ्यः अन्नम्, अन्नेन रेतः, रेतसश्च पुरुषः क्रमेण जायन्ते। एतेषु विषयेषु अन्यमपि विवरणं विविधेषु वैदिकग्रन्थेषु उपलभ्यते। अस्माभिः अत्र चर्चितमस्ति, तेन वैदिकसाहित्ये सृष्टिविज्ञानस्य विस्तृतं विवरणं प्रमाणितं भवति। अस्यैवाधारेण साम्प्रतं वयं भारतीयज्ञानपरम्परायां संस्कृतभाषायाः वैदिकसाहित्यस्य च महत्त्वम् अवगच्छामः। आसाम्प्रतं वयं वैदिकसाहित्ये सृष्टिविज्ञानम् इति विषये वार्तां शृण्वन्ति स्मः। वार्ताकाराः आसन् डॉ श्रुतिकान्तपाण्डेयः। अनेनैव सह कार्यक्रममेतत् समाप्तिमाप्नोति। नमस्कारः।